श्री महाकाल कवच श्री भैरव उवाच अथ वक्ष्यामि देवेशी कवचं मंत्रगर्भकं मूलमंत्रस्वरूपं च विश्वमंगलकाभिधं सर्वसंपत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्य परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्च बीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद् विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद् भवेत् गुह्यात् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहौ प्राप्नुयात् परमां गतिं
धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति स शास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति शिष्येभ्यो वश्ये तस्य जगद् भवेत्
गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्निवा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः
रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्निवा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति
सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मंत्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्याम्ये बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रींकारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान् मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेद् दक्षिणेष्वपि महाकालः पश्चिमे व्यात्
दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद्भवेत् गुह्यात् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्निवा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं देवी ह्रींकाररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वाङ्गे मम सर्वदा अन्तर्वहनिश्च मां पातु
देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्ष्यतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्येतस्य जगद् भवेत् गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्निवा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशी कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्याति गुह्यपरमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महेश्वर्यप्रदं शिवीं कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालश्च देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितं धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खट्वाङ्गचरमधरं देवं वरदाभयपाणिकं शूलहस्तं च खट्वाङ्गधारिणं मन्त्रनायकं पिनाकहस्तं देवेशं तोमरं बिभ्रतं विभुं प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत् एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम् ॐ ह्रं शिरः पातु मे कालः ललाटे ह्रीं सदा मम ह्रंकारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ सव्येन सौ मम ह्रींकारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभिं पातु सततं
देवी ह्रींकाररूपिणी अव्यान्वे लिंगदेशं च ह्रीं रक्षेत् गुह्यदेशके कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडक्षाक्षरः पातु सर्वांगे मम सर्वदा अन्तर्वहनिश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु महोग्रो मां सदा पातु ममेन्द्रियसमूहकं शिवो ममेन्द्रियार्थेषु रक्षयेत् दक्षिणेष्वपि महाकालः पश्चिमे व्यात् दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमाप्नुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं ततः त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरतुल्येष्टो कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यो वश्ये तस्य जगद् भवेत् गुह्यात् गुह्यतरं गुह्यं महारुद्रेण भासितं रवौ भूर्जे लिखेद्वरमा स्वयंभूः कुसुमस्रजा कुम्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्निवा बाहौ प्राप्नुयात् परमां गतिं धनकामो लभेद्वित्तं पुत्रकामो लभेत् प्रजां सर्वान् रिपून् रणे जित्वा कल्याणी गृहिमाविशेत् यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वकवचं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यं च गोपनीयं स्वयोनिवत्